दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः। नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्याम् नमः। मयस्कराय च निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। नमः शिवाय च ज्योतिष्टोमात्मने कनिष्ठिकाभ्याम् नमः। शिवतराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः। नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च दर्शपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषट्। मयस्कराय च निरूढपशुबन्धात्मने कवचाय हुम्। नमः शिवाय च ज्योतिष्टोमात्मने।